दशरथकृतश्रीशनैश्च राष्टकं दशरथ उवाच कोणोऽन्तको रौद्रयमोथब्रुः कृष्णः शनिः पिङ्गला मन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरा किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपण्णगाश्च पीड्यन्ति सर्वे विषमस्ति तेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च यो कीटपतङ्गभृङ्गः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वणानि यत्र सेनानि वेषा पुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माश्यगुणान्न दानैर्लोहेन नीलाम्बरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकुले यमुनातटे च पुण्यजले गुहायाम् यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्ठा स्वयम्भूर्भुवनत्रयस्य त्राता हरिः संहरतेऽपि नाकी एकस्त्रिधारुग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुभान्धवैश्च पटेच्छसौख्यम् भुवि भोगयुक्तम् प्राप्नोति निर्वाणपदं परं सः इति श्री दशरथप्रोक्तं श्रीशनैश्चराष्टकम्